धर्मात्मकामोक्षं च बिन्दति धर्मशीर्षामशिर्षायन देयो यो यदि महादास्यति सपापीयान् भवति सहस्रावर्तनात् स्वयं काममधीते तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति समाग्नि भवति चतुर्थामनसुन्दमति सविद्यावान् भवति इदं अधर्मणा भाग्यं ब्रह्मणाभ्यां वरणं विद्यां न विवेकि कदात्मनीते यो द्रुपान् पुरे ददते सवे श्रवणोपामो भवति मूलाद्यैर्ददते सोनान् भवति समेन्द्रावान् भवति यो मोदगतः आश्रेण ददते सदाञ्चितफलमवाप्नोति स्योत्साद्ये ददते